ॐ सहनां भवतु सहनं भुनक्तु सह वीर्यं करवावहै तेजस्विनां मदितमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। यं सेवासमुपासते शिव इति ब्रह्मेति वेदान्तिनो बहुधा बौध इति प्रमाणपटवः कर्तेति नैयायिकम् अहं नित्यसजैन शासनार्था कर्मेति मीमांसका सोऽयं वै विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगवीर्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं श्रीगणेशाय नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायनोवाच श्रुत्वा धर्मानुशेषेण पावनानि च सर्वश युधिष्ठिरः शान्तरावं पुनरेवाभिभाषत। युधिष्ठिरुवाच किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाशुभं को धर्म सर्वधर्माणां भवतः परमो मतः किञ्च पन्मुच्यते जन्तु जन्मसंसारबन्धनात्। विष्णुवाच जगत्प्रभु देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यानं स्तुवन्नमस्य च यजमानस्तमेव च अनादि निधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षस्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवं एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुनरीकाक्षरस्तवैरचेन सदा परं यो महत्तेजः परं यो महत्तपः परं यो महद्ब्रह्म परं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् स प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूताय। श्री ओं नमो भगवते वासुदेवाय। ओम विश्वं विष्णु वषट्कारं भूत भव्य भूत प्रभु भूत कृत भूत भूतभाव भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुष साक्षी क्षेत्रज्ञोक्षर च योगो योग विधाने प्रधान पुरुषस्वर नारसिंह पुरुषमान केशव पुरुषोत्तम सर्व सर्व शिवस्थान भूतादि अव्यय संभव भावनो वर्ता प्रभव प्रभरीश्वर स्वयंभू शंभुरादित्य पुष्कराक्षो महासुर अनादि निधनो दाता विधाता धातुरुत्तम प्रमेयो ऋषिकेश पद्मनाभो मर प्रभु विश्वकर्मा मनस्तोष विश्वास अग्राय शाश्वत कृष्ण लोहिताक्ष प्रसादन प्रभुदस्य गोधाम पवित्र मंगलम परम ईशान प्राणद प्राण यश शश प्रजापति हिरण्यगर्भ भूगर्भ माधव मधुसूदन ईश्वर विक्रमी धर्मी मेघा विक्रम क्रमानुतमधुरादश कृतज्ञ कृतरात्मवान सुरेश शरणं सर्व विश्वरेता प्रजाभ अह सोम सर्वव्याघ प्रत्यय सर्वदर्शनाज सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युत वृषा कपिरमयात्मा सर्वयोग विनिश्रुत वसुर्वसुर्मणा सत्य समात्मा समित सम अमोघ पुनरिकाक्ष वृषा कर्मा वृषा कृति रुद्र बहुजुराभ विश्वयोनि शुचिश्रवा अमृत शाश्वत स्थानो वरारोहो महतपा सर्वग सर्वविद्वान् विश्वक्षेणो जनार्दन वेदो वेद वेद्वाङ्गो वेदाङ्गो वेदवेत्कवि लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्व्यूह चतुर्दश चतुर्भुजी प्राजुषं भोजनं भक्ता सहिष्णु जगदादिजानको विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामन प्रासुरमोघ सुरचिता अतीन्द्र संग्रह सर्गोदूतात्मा नियमो यमो वेदो वेदि सदा योगी वीरः माधव मधु अतीन्द्रियो महामायो महोत्साहो महाबल महाबुद्धि महावीर्यो महाशक्ति महादुति अनिदेश वपु श्रीमान्मयात्मा महाधृतुक महेश्वासो महीभर्तस्य निवास शताङ्गति अनिरुद्धसुरानन्दो गोविन्दो गोविन्दापति मरीचिद मनोहंस सुपर्णं पुष्पोत्तमं हिरण्यनाभसुतपा पद्मनाभ प्रजापति अमृत सर्वदक सिंह सन्दाता सन्धिमान स्थिर अचोदुर्मसणसस्ता विश्रुतात्मा सुरारिहा गुरु गुरु तमोधाम सत्य सत्य पराक्रम निमिषो निमिषस्रविवाचस्पतिरुदारधि अग्रणिकामणि श्रीमान्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा समृत संप्रमर्दनः समर्थको वा निरनिलोधरणीधरसो प्रसाद प्रसन्नात्मा विश्वधुविश्वभुगुसत्कर्ता सत्पुत्र साधु जन्म नारायणो नरसंख्यो प्रमेयात्मा विशिष्ट सिद्धार्थ सिद्धि संकल्प सिद्धि सिद्धि साधन वृषाहि वृषभो विष्णु वृष पर्व वृषोदर वर्धनो वर्धमानश्च विविक्त सति सागर सुभज दुर्धरो वाग्मी महेन्द्रो वसुधो वसुनैकरूपो बृहद्रूपसुपि विश्वप्रकाशन ओजस्तज्योतिधर प्रकाशात्म प्रतापनम रुद्रस्वचक्षरो मन्त्रचन्दा सुभास्कर द्वितीय अमृतं सद्भवभानु सस बिन्दु सुरसुर औषधं जगत सतुशत धर्म पराक्रम भूत भव्य भवनाथ पवन पावनो नलकाम महाकाम कृतान्त काम काम प्रत प्रभु युगादिकृत आवर्तो नैकमाय महासनाद्रसो व्यक्तरूपस्य सहस्रजितेनन्दजितिक्षो विशिष्यशिखण्डिनौ सौर्ष क्रोधः क्रोधकर्ता विश्वबाहु महीधर अच्युत प्रसिद्ध प्राण प्राणद वासवानुजवापानिदेशान मत मत प्रतिष्ठित स्कन्द स्कन्धधर तुर्य वरद वायुवाहन वासुदेव बृहद्भानुराधिदेव पुरन्दर अशोकस्थान सारसुर सौरिजनेश्वर अनुकूल सदावर्त पद्मी पद्मनि वीक्षण पद्मनाभविन्दाक्ष पद्म गर्भसरिभूत महर्षि रुद्ध वृद्धात्म महाक्षो गरुणध्वज अतुल सर्प भीम समयज्ञो हविहरि सर्वलक्षण लक्षण लक्ष्मीमान समिति जय विक्षर रोहितो मार्गो हेतु दामोदर स महीधरो महाभागो वेगवानमितासन उद्भव क्षोभन देव श्रीगर्भ परमेश्वर कारणं कारणं कर्ता विकर्ता गहनो गुह व्यवसाय व्यवस्थान संस्थान स्थान ध्रुव पर दिवर्म पुष्ट सुपेक्षण राम विराम वीर्ज मार्गो नयो नयो नय। वीरशक्तिमतां शशो धर्म धर्म विद्युत्तमो वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दक्ष च ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र समो सर्वदक्षो विश्रामंशो दक्षिण विस्तार स्थावर स्थाणु प्रमाणं बीजमप्ययम् अर्थो महाकोशो महाभोगो महाधन अनिविणस्त विश्वभूधर्म युपो महामुख नक्षत्रनेमि नक्षत्र समो शमिहन यज्ञ महेश सकर्तु सत्रं सदांगति सर्वदर्शि विमुक्तात्मा सर्वज्ञानमुत्तमं सुव्रत सुमुख शुक्ल सुख ससुखद सुयत् मनोहर चित्तकृतो वीरबाहु विदारण स्वापन ससो व्यापिनेकात्मनेक कर्म कृतो वत्सरो वत्सरो वत्सिरत्न गर्भधनेश्वर धर्मगुप्त धर्मगुप्त धर्म सदा सक्षरम अक्षरम अविज्ञात सहस्र सुविधा कृतलक्षण गभस्तिनेमि सत्वस्त सिंहो भूत महेश्वर आदिदेव महादेव देवेशु देवोद्गुरु उत्तर गोपतिर्गुप्ता ज्ञान गम्य पुरातन शरीरभूत भोक्ता कपिन्द्र दक्षिण सोमपोमृतप सोमपुरु जित पुरुषोत्तम विनय जय सत्यसंगोदास असतदापदे जीवो विनयदास अक्षय मुकुंद मित विक्रम अंबोनितिरंतात्म महोदधि संयतकाचो महास्वभाव सीता मित्र प्रमोदनम आनंदो नंदनो सत्य धर्म त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञ मेदिनी पति त्रिपदश दशाध्यक्ष महाशुंग कृतांकृत महाराव गोविंद सुषेण कनकागति गुह्यो कबीरो घन गुप्त चक्र गदाधर वेदा संगोचिता कृष्ण द्रोण संकर्षण च्युत वरुण वारुण वृक्ष पुष्कराक्ष भगवान भगानंदी वनमाली हर विदय आदित्य ज्योतिरादित्य सहिष्णु सत्तम सुतन वाखंड परसद अरुण द्रविण प्रद दिवस सर्वदग्व्यासो वाचस्पति रयो निजति श्याम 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 निर्वाणं भेषजं भिषक् कन्यासकुच्छम शांतो निशा शांति परायण शुभंग शांति दश कौमुद कुबलेश गोहित गोपतिर्गोप्ता वृषभाक्ष वृषप्रिया अनिवर्ति निवृत्तात्मा संकेताक्षम को शिव श्रीवत्स वक्ष श्रीवास श्रीपति श्रीमतामर श्री दासी श्रीनिवास श्रीनिधि श्री विभावन श्री धर श्री कर श्री असीमान लोकोत्रयाश्रय सप्तंशता आनंदो नंदी ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कृष्ण संशय उदीर्ण सर्वता चक्षुर्णी ससासत श्री भूषय भूषण भूति विशोक अशोकनाशना आचिस्मान जेता कुंभ विशुद्धात्मा विशोधन अनिरुद्ध प्रतिरथ प्रतिम्नमित विक्रम काल नेमिन्या वीर सौरी सूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशी हरि काम देव काम बाल काम कांतकृता कम आणि देशव पुष्ण वेदनंत धनंजय ब्राह्मण ब्रह्मगत ब्रह्म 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 विवर्धन ब्रह्मविद ब्राह्मण ब्राह्मी ब्राह्मण ब्राह्मण प्रिय महाक्रम महाकर्म महातेजा महोरग महाकर्तु महायजो महायज्ञ महावि स्तवे स्तव प्रिय स्तम स्तुति स्तोत्रण प्रिय पूर्ण पुरिता पुण्य पुण्य कीर्ति नामय मनोजव स्थिर करो वसुरेता वसुप्रद वसुप्रदो वासुदेव वसुर वसुर मना हवि सद्गति सद्गति सत सत्पति सत्परायण सौर शनि यदि शशि शनिवास शिवामना भूतावास वासुदेव सर्वासुनि नल दर्प हादर्प दुर्दप्त दुर्दुर्था पराजितम विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमान अनेकमूर्ति रव्यक्त शता मूर्ति शतानन एकोनेक सवाकंक यथ तद्वन उत्तम लोक बंधु लोकनाथ माधव भक्तवत्सल सुवर्णवर्ण हेमांग वरांग चंद्रांग वीर विषम सुनतिता शिरसला चलामानि मानंदो मानलोक स्वामी तिलोक सुमेघा मेघ जोधन्य सत्यम एकाधराधर तेजो वृषोदिधर सर्व सत्र प्रतांबर प्रगहनेक रहो व्याकरणेक संगो कदागजम चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विद कपा समावर्त निवृत्तात्मा दुर्जय दुर्तिक्रम दुर्लभ दुर्गम दुर्ग दुरावासु दुरारिहा शुभांगो लोक शारंग सुतंतु स्तंतु वर्धन इंद्रकर्म महाकर्म कृतकर्म कृताकर्म उद्भव सुंदर सुंदर रत्न नाभसुलोचन अर्को वाजसन संगी जयंत सर्व विजयी सुवर्ण बिंदु रक्षोभ सर्व वागीश्वर महार्थ महागत महाभूत महानिधि कुमुद कुंदर कुंद प्रचिन पावन नीलामृत समृत वपु सर्व सर्वतमुख सुलभ सुरत सिद्ध चतुर् सिद्ध आपण नगर धतुमर सरस्ताणु नंद्रणी सुधन सहस्राजी सप्तजिह सप्तदा सप्तवाहन मूर्ति गोचिंदो भय कृतनाशन अनुग्रह सुल गुण गुणी गुण महान दूत स्वादत स्वास प्राकम सवन सुवर्धन भारत योगी योगी सर्वकामदा श्रम शमन शम सुपर्ण वायुवाहन धनुधर धनुर्वेद धनुधमताधम अपराधी सर्वसाव नियंता नियमो यम सत्यवान सात्विक सत्य धर्मपरायण अभिप्राय प्रिया हो प्रिय कृतिवर्धन विहाय सकति ज्योति सुरुचि होत भोग रवि विलोचन सूर्य सविता रविलोचन अनंत होत भोक्ता सुखद होने के जोकर जानी वणी सदा मर्षि लोकाधिष्ठमद्भुत सना सनातन आत्मा कपिल कपिल विय स्वस्ति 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 भूस्वस्ति दक्षिण रुद्र कुंडली चक्र विक्रम मुदित शासन शब्दाधिक शब्द साहस शिर सर्वरी करा क्रूर दक्ष दक्षिण क्रमणाम रविद्व तम विता भय पुण्य श्रवण कीर्तन उत्तान दुष्कृति पुण्य दोष वीर रक्षण संतो जीवन परिवस्थित अनंत रूप अनंत सुजिता मन्यु भयापह चतुरस्थो गभीरात्मा विदेशो व्याधिशो दिशा नादि गुरु लक्ष्मी सुवीर रुचिरांगति जन्नो जन जन्मादि भीमो भीमो पराक्रम आधार नीलधाता पुष्प हस प्रचाकर ऊर्ध्वग सत्पथाचार प्राण प्रणव अपान प्रमाण प्राण नीलय प्राण पुत्राण जीवन तत्व तत्व विदेकात्मा जन्म मृत्यु जरातिका भूर्भुव सर्वस्तार सविधा प्रपितामह यज्ञ यज्ञपति यज्ञ यज्ञ यज्ञवाहन यज्ञ बुद्धि यज्ञ कृति यज्ञ यज्ञ भुग साधन यज्ञान कृति यज्ञ गुह्यमन्न मन्ना देव च आत्मयोनि स्वयं जात वैखान सामगायन देवकी नंदन सदाशक्ति सभापनासन शंख पुनंद की चक्र सांग धर्मगत दुरर्थांग पाण रक्षोभ सर्व प्रहणित ओम नमः इति इति कीर्तनीय स केशवस्य महात्मनो नाम्नां सहस्रं दिव्यनाम शेषं प्रकृतितं यादं शृणुयात् नित्यं यच्चापि परिकीर्ति यज्ञा शुभं प्राप्नुयात् किञ्चित् समुद्र च मानव वेदान्तको ब्राह्मणः क्षत्रियो विजयी भवति वैश्य धन समृद्ध स शूद्र सुखम् आप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममथादिजातमाप्नुयात् कामान् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान सदस्ताय शुचि सद्गतमानस सहस्रं वासुदेवस्य नाम्नां मे प्रकृतिः ते स प्राप्नोति विपुलं नाति प्राधान्यमेव च अचलं श्रेयम् आप्नोति श्रेयः प्राप्नोति न भयं क्वचित् आप्नोति वीर्यं तेजस्विन्दति भवति रोगोदिति मानबलरूपगुणानुता रोगार्धमुचित रोगाद्बद्धमुचित बन्धनाद् भयान्मुचित भीतस्तु मुचित आपनापद दुर्गाणि तिरात्यासु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितो वासुदेव सर्वमर्थे वासुदेवपरायणं सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधि भयं नैवोपजायते। एवं सम्मतीया न श्रद्धा भक्तिसमन्विता युजयात्मा सुखशान्ति सिद्धिस्मृतिकृतिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ति पुण्यानां भक्तानां पुरुषोत्तमे। दोषचन्द्रनक्षत्र खन्दिजौर्महोदधि वासुदेवस्य वीर्येण विद्युतानि महात्मनः ससुरासुरगन्धर्व सहायक्षौरकराक्षसं जगद्दोषे वर्तते कृष्णशास्त्राचरणम् इन्द्रियाणि मदबुद्धि सतं तेजोबलं धृतिं वासुदेवात्मानां क्षेत्रं क्षेत्रज्ञेव च सर्वागमानमाचार प्रथमपरिकल्पते। आचार प्रभव धर्मो धर्मस्य प्रभुरच्युतरुषय पितरो देवा महाभूतानि धातव जङ्गमाजङ्गमं चेतं जगन्नारायणध्वं योगकरणं तथा सङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्रं विज्ञानमेत सर्वजनार्दनात् एको विष्णुमहादूतं पृथग्भूतान् केशवं त्रिलोकात्मा भूतात्मा भुक्तविश्वं भुगम् इमं सं भगवतो विष्णु व्यासं कृतं पठति चेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमुजं देवं जगदाप्रभाप्यं भजन्ति ये पुष्कराक्षं ते यान्ति पराभवम् हृदयन्ति पराभवं नमः इति श्रीमन्महाभारतसन्ददेवयाचिकामानु शासनिकपर्वणि धर्मस्य भीष्म युधिष्ठिर संवादे श्री विष्णु दिव्य सहस्रनाम स्तोत्र संपूर्ण श्रीकृष्णार्पणमस्तु।